यत्र पाठ प्रवर्तते यत्र सर्वाणि तीर्थानि प्रयागादीनि तत्र वै सर्वे देवाश्च ऋषयो योगिनः पण्डगाश्रये गोपाला गोपिका वापि नारदो तव पार्षदै सहायो जायते शीघ्रं यत्र गीता प्रवर्तते यत्र गीता विचारस्य पाठनं श्रुतं तत्राहं निश्चितं पृथ्वी निवसामि सदैव हि गीताश्रयोऽहं तिष्ठामि गीता मे चोत्तमं गृहम् गीता ज्ञानमुपाश्रित्य त्रिलोकान् पालयाम्यहम् गीता मे परमा विद्या ब्रह्मरूपा न संशयः अर्धमात्राक्षरा नित्या स्वनिर्वाच्य पदात्मिका चिदानन्देन कृष्णेन प्रोक्ता समुगतोऽर्जुनं वेदत्रयी परानन्दा तत्त्वज्ञानमञ्जसा योष्टादश जपे नित्यं नरो निश्चलमानसः ज्ञानसिद्धिं सलभते ततो याति परं पदम् पाठे समर्थसम्पूर्णे तदर्थं पाठमाचरे तदा गोदानजं पुण्यं लभते नात्र संशयः विभागं पठमानस्तु गङ्गास्नानफलं लभेत् शरणं संजपमानस्तु सोमयागफलं लभेत् एकाध्यायन्तु यो नित्यं पठते भक्तिसंयुतः रुद्रलोकमवाप्नोति गणो भूत्वा वसेत् चिरम् अध्यायश्लोकपादं वा नित्यं यः पठते नरः सयाति नरतां यावत् मनुकालं वसुन्धरे गीताय श्लोकदशकं सप्तपञ्चचतुष्टयं रौद्रीनेकं तदर्थं वा श्लोकानां यः पठेत् नरः चन्द्रलोकमवाप्नोति वर्षाणामयुतं ध्रुवम् गीतापाठसमायुक्तो ऋतमानुषतां व्रजेत् गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमम् गीते चुच्चार संयुक्तो
क्रियमाणो गतिं लभेत् गीतार्थश्रवणासक्तो महापापयुतोऽपि वा वैकुण्ठं समवाप्नोति विष्णुना सह मोदते गीतार्थं ध्यायते नित्यं गीतार्थं ध्यायते नित्यं गीतार्थं ध्यायते नित्यं कृत्वा कर्माणि भूरिशः जीवन्मुक्तस्य विज्ञेयो देहान्ते परमं पदम् गीतामाश्रित्य बहवो भूभुजो जनकादयः निर्धूतकल्मषालोके गीतायाः परं पदम् गीताया पठनं कृत्वा महात्म्यं नैव यः पठेत् वृथा पाठो भवेत् तस्य श्रम एव वृथा हुतः एतन्माहात्म्यसंयुक्तं गीताभ्यासं करोति यः गीताभ्यासं करोति यः तदत्फलमवाप्नोति दुर्लभं गतिमाप्नुयात् सूत उवाच महात्म्यमेतद्गीताय मया प्रोक्तं सनातनं गीतान्ते च पठेद्यस्तु यदुक्तं तत्फलं लभेत् इति श्रीवराहपुराणे श्रीगीतामाहात्म्यं सम्पूर्णम् एतत् फलं श्री परमेश्वर